स्वागतं सुस्वागतं। मुम्बै विद्यापीठस्य संस्कृतविभागेन तथा च ऋतायनम् इति संस्थया आयोजितम् अस्ति संस्कृतदिनम्। अहं गौरी कुलकर्णी पुनरेकवारम् अस्मिन् कार्यक्रमे सर्वेषां स्वागतं व्याहरामि। अहं सर्वान् मान्यवरान् निवेदयामि यत् भवन्तः सर्वे कृपया रङ्गमञ्चे आगत्य आसनग्रहणं करोतु। डॉक्टर रवीन्द्र मोळे महोदयः अस्माकं प्रमुखः अतिथिः। डॉक्टर शकुन्तला गावडे महोदया अस्माकं विभागस्य प्रमुखा तथा सहायका प्राध्यापिका। डॉक्टर माधवी नरसाळे महोदया अस्माकं विभागस्य सहयोगी प्राध्यापिका। डॉक्टर ताजणे महोदया अस्माकं विभागस्य सहयोगी प्राध्यापिका। सरस्वती विद्यायाः देवता अस्ति, अतः तस्याः स्मरणं कार्यक्रमस्य प्रारम्भे करणीयं योग्यं खलु। अहं संस्कृतविभागस्य संशोधनसहायिकां डॉक्टर मेधा देशपाण्डे महोदयां सरस्वतीस्तवनार्थम् आह्वयामि। सुरासुरैस्सेवित पादपङ्कजा करे विराजत् कमनीय पुस्तका विरिञ्चि पत्नी कमलासनस्थिता सरस्वती नृत्यतु वाचि मे सदा। नमस्ते शारदे देवी सरस्वती मतिप्रदे वसत्वं मम कण्ठाग्रे सुरागकर्णी भव सुरागकर्णी भव। वन्दे त्वां सरस्वतीं ज्ञानरूपिणीं वन्दे त्वां सरस्वतीं ज्ञानरूपिणीं रसिकहृदयवीणा रसिकहृदयवीणा झङ्कारकारिणीं वन्दे त्वां सरस्वतीं ज्ञानरूपिणीं। प्रज्ञाया हृतं भरा विश्वतोमुखी प्रतिभाया नवनवीन कल्पनोन्मुखी वाग्देवी यान्तस्थापि च बहिर्मुखी विविधगुणालङ्कारो विविधगुणालङ्कारो ज्वलविलासिनीं वन्दे त्वां सरस्वतीं ज्ञानरूपिणीं रसिकहृदयवीणा रसिकहृदयवीणा झङ्कारकारिणीं वन्दे त्वां सरस्वतीं ज्ञानरूपिणीं ज्ञानरूपिणीं ज्ञानरूपिणीं। धन्यवादाः। धन्यवादाः मेधा महोदये। दीपप्रज्वलनं कृत्वा अस्य कार्यक्रमस्य औपचारिकम् उद्घाटनार्थम् अहं सर्वान् मान्यवरान् प्रार्थयामि।
धन्यवादाः। अधुना अहं विभागप्रमुखां डॉक्टर शकुन्तला महोदयां निवेदयामि यत् सा अस्माकं प्रमुखातिथेः सत्कारं करोतु। धन्यवादाः। अधुना स्वागतपरं भाषणार्थं तथा च विभागस्य वार्षिकवृत्तपठनार्थं विभागप्रमुखां मान्यां डॉक्टर शकुन्तला महोदयां प्रार्थये। नमो नमः। अमलकमलसंस्थां लेखनी पुस्तकोद्यत् करयुगलसरोजा कुन्दमन्दारगौरा धृतशशधर खण्डोल्लासिकोटिचूडा भवतु भवभयानां भङ्गिनी भारतीनः सुरमौलिमणिद्युतिशुभ्रकरं विषयादिमहाभयर्णवहरं निजकान्तिविलोमितचन्द्रशिवं तव नौमि सरस्वती पादयुगं। नमो नमः। स्वागतम्। अयि मान्याः अतिथिपदम् अलङ्कुर्वाणाः वन्दनीयाः रवीन्द्रमुळे महाभागाः अभ्यागताः विद्वद्वरेण्याः छात्राः विभागस्य प्राध्यापकाः संस्कृतप्रेमिणः सुहृदः सर्वे श्रोतारः च सर्वेभ्यः भूयांसि नमांसि। संस्कृतदिनसमारोहे समुपस्थितेभ्यः सर्वेभ्यः हार्दं स्वागतं व्याहरामि। प्रोल्लसितं मे मनः सर्वेभ्यः स्वागतं व्याहर्तुं। संस्कृतदिनं नाम संस्कृतानुरागिणां कृते प्रमोदस्य विषयः खलु। अद्य तु द्विगुणितः आनन्दः, यतः कोरोनाकालादनन्तरं वयं सर्वे अत्र कार्यक्रमेऽस्मिन् साक्षात् सम्मिलितः, न तु यन्त्रमाध्यमेन आभासीरूपेण। श्रावणपौर्णिमायां दिने संस्कृतदिनस्य आयोजनं प्रतिवर्षं क्रियते। एतस्मिन् वर्षे अस्माभिः संस्कृतसप्ताहस्य आयोजनं कृतं। घटस्थापनादिनात् आरभ्य प्रचलन् एतस्मिन् सप्ताहसमारोहे आन्तर्जालमाध्यमेन अस्माभिः अभिराज राजेन्द्रमिश्रः, ब्रजकिशोर स्वाई, गिरीशनाथ झा, श्रुति कानेटकर एतेषां विदुषां व्याख्यानामृतस्य रसपानं कृतं। संस्कृतसप्ताहस्य समापनकार्यक्रमः अद्य संस्कृतदिनरूपेण सभाजयामः। नवरात्रपर्वणः मङ्गलसमये शक्तेः उपासना क्रियते। गिर्वाणभाषा एषा वाग्देवतायाः एव रूपं। तस्याः प्रसादनार्थं क अन्यः उपायः वर्तते खलु। परम आदरणीयाः विद्वद्वरेण्याः ज्येष्ठाः ज्ञानवृद्धाः प्राध्यापक डॉक्टर रवीन्द्रमुळे महोदयाः कार्यक्रमस्य प्रमुखातिथिपदम् अलङ्कुर्वन्ति। महोदयैः अस्माकं निमन्त्रणं सपदि एव स्वीकृतं, तस्मात् ते धन्यवादार्हाः, अनुगृहीताः वयं सर्वे। अत्र भवद्भ्यः मम सादरं प्रणामाः, तथा च संस्कृतविभागतः ऋतायनतः हार्दं स्वागतम्। अत्र समुपस्थितेभ्यः सर्वेभ्यः प्राध्यापकेभ्यः, छात्रेभ्यः तथा च संस्कृतानुरागिभ्यः हार्दं स्वागतं। कार्यक्रमे समागतानां गुणवद्भ्यः छात्रेभ्यः हार्दम् अभिनन्दनं, पुनरपि स्वागतम्। अधुना संस्कृतविभागस्य वार्षिकं वृत्तं प्रस्तौमि। संस्कृतविभागस्य वृक्षः ख्रिस्ताब्दस्य 19विंशतितमे 63 प्रादुर्भवत्। प्राध्यापकः वेलणकर, प्राध्यापकः मायणकर, प्राध्यापकः सदाशिव डांगे, प्राध्यापिका सिंधु डांगे, प्राध्यापिका अलका बाकरे, प्राध्यापिका उमा वैद्य, प्राध्यापिका गौरी माहुलीकर एते ऋषिवराः इव विद्वांसः विदुषः च संस्कृतविभागप्रमुखस्य पदं भूषितवन्तः। संस्कृतं जनाय इति बोधवाक्यम् अनुस्मरन् विभागस्य प्राध्यापकगणः संस्कृतस्य अध्यापने तथा च संशोधने रतः। सर्वेषां भूरि परिश्रमेण संस्कृतविभागस्य वृक्षः कुसुमफलान्वितश्च।
गतवर्षं संस्कृतविभागेन ऋतायनसंस्थया सह प्राध्यापक सदाशिव डांगे जन्मशताब्दीमहोत्सवनिमित्तेन नानाविधव्याख्यानशृङ्खलाणाम् आयोजनं कृतम्। प्राध्यापक राधावल्लभत्रिपाठीमहोदयाः जन्मशताब्दीवर्षस्य उद्घाटनं कृतवन्तः। महाभागाः भारतीयसाहित्यशास्त्रम् एतं विषयम् अनुसृत्य 3 व्याख्यानानि दत्तवन्तः। पंचकंना स्मरेन् नित्यम् इति विषयम् अधिकृत्य व्याख्यानमालायां प्राध्यापिका गौरी माहुलीकर, डॉक्टर अरुणा ढेरे, डॉक्टर मृणालिनी नेवाळकर एताभिः विदुषिभिः प्रातस्मरणीयान् अहल्या, द्रौपदी, सीता, कुन्ती, मन्दोदरी तारान् अधिकृत्य दत्तानि व्याख्यानानि स्त्रीवादस्य समीक्षापराणि आसन्। अनुवादः तन्त्रं मन्त्रश्च इति विषयम् अधिकृत्य व्याख्याने दत्तवती डॉक्टर अंजली पर्वते महाभागाः। प्राध्यापिका उमावैद्यमहोदयायाः पाणिनि तथा च योगवासिष्ठम् एतौ विषयौ अनुसृत्य व्याख्याने प्राध्यापिका वर्षा शिरगांवकर महोदयायाः इतिहासपुराकथाश्च तथा च सिद्धार्थवाकणकर महोदयस्य हस्तलिखितशास्त्रम् एतानि व्याख्यानानि उद्बोधपराणि आसन्। प्राध्यापकः सदाशिव डांगे जन्मशताब्दी महोत्सवस्य समापनं चर्चासत्रेण जातम्। प्राध्यापक सदाशिव डांगे महोदयानां भारतविद्यायां योगदानं, दट इज कॉन्ट्रिब्यूशन ऑफ प्रोफेसर S.A. डांगे टू इंडोलॉजी, एतत् चर्चासत्रं डांगे महोदयस्य 100तमे जन्मदिने नाम ऑगस्ट मासस्य 23तमे दिनाङ्के आयोजितमासीत्। वैदिकवाङ्मयं, पुराकथा, महाभारतं, तत्त्वज्ञानम् एतेषु विषयेषु डांगे महोदयानां योगदानस्य विश्लेषणं विदुषिभिः साधु प्रतिपादितम्। संस्कृतविभागेन संस्कृतसंशोधनाय शिष्यान् प्रेरयितुम् इमर्जिङ्ग् ट्रेण्ड्स् इन् संस्कृत रिसर्च् इति विषयम् अधिकृत्य व्याख्यानमाला आयोजिता। प्राध्यापकः विजयपण्ड्या, मल्हारकुलकर्णी, निर्मला कुलकर्णी, राजश्री मोहाडिकर, गिरीश चानी, हेमन्तराजोपाध्ये एतेषां व्याख्यानानि शोधछात्राणां कृते मार्गदर्शनपराणि आसन्। व्याख्यानमाला एषा संस्कृतसंशोधनस्य विविधान् आयामान् ज्ञातुम् अतीव उपयुक्ता आसीत्। संस्कृतं जनाय इति विभागस्य बोधवाक्यमस्ति। तमेव अनुसरन् संस्कृतभाषायाः प्रचाराय प्रसाराय च KG to PG इति न्यायेन संस्कृतविभागेन ऋतायनसंस्थया तथा च इंडियन एजुकेशन सोसाइटी संस्थायाः संस्कृतकेन्द्रेण सह कथाकथनं, गीतगायनं स्पर्धाणाम् आयोजनं शालेयस्तरे अपि कृतम्। आषाढमासे कालिदासदिनस्य औचित्यं साधयित्वा कालिदासस्य साहित्यं तथा च चित्रकला एतम् अनुसृत्य डॉक्टर पंकज भांबूरकर महोदयस्य व्याख्यानम् आयोजितमासीत्। His topic was an appreciation of paintings of the heroines in मालविकाग्निमित्रम् and अभिज्ञानशाकुन्तलम्। संस्कृतविभागेन प्रभातरञ्जन सर्कार नाम आनन्दमूर्तीणां बहुविधयोगदानम्, आनन्दमूर्ति's multifarious contribution to philosophy, language and culture इति विषयकं राष्ट्रीयचर्चासत्रमेकम् आयोजितम्। भारतीय दार्शनिक अनुसंधान परिषदः अध्यक्षः SR भट्ट महोदयाः प्रमुखातिथिरूपेण उपस्थिताः आसन्। मुम्बै विद्यापीठस्य संस्कृतविभागः, भक्तिवेदान्तशोधकेन्द्रं तथा च स्वीडनदेशस्य स्टॉकहोल्म विद्यापीठम् एतैः मिलित्य वैष्णवसम्प्रदाये भक्तिः इति विषयस्य उपरि आन्तरराष्ट्रीयचर्चासत्रस्य आयोजनं कृतम्। पूज्य श्री गोवत्स स्वामिनः उद्घाटनभाषणेन चर्चासत्रस्य प्रारम्भः जातः। अमेरिकायाः ओरोरा विद्यापीठतः गोपालगुप्ता महोदयेन बीजभाषणं प्रस्तुतम्। सोफाया विद्यापीठ जपानतः कियोकाजु ओकिता, उताह स्टेट विद्यापीठतः रविगुप्ता, ऑक्सफोर्ड विद्यापीठस्य हिंदू अध्ययन केन्द्रतः केनेथ वाल्पे एते आन्तरराष्ट्रीयाः विद्वांसः शोधपत्रान् पठितवन्तः। परम आदरणीय त्रिदंडी चिनाजियार स्वामिनः भाषणेन चर्चासत्रस्य समापनकार्यक्रमः सञ्जातः। मुम्बै विद्यापीठस्य लघुशोधप्रकल्प अनुदानेन प्रकल्पद्वयं पूर्णतां गतः।
डॉक्टर माधवी नरसाळे अथर्ववेदपरिशिष्टस्य उपरि शोधप्रकल्पं कृतवती। तथा च डॉक्टर शकुन्तला गावडे गोवर्धनमाहात्म्यस्य उपरि प्रकल्पं पूर्णतां नीतवती। तथा च मराठी विश्वकोशस्य जागतिकधर्मतत्त्वज्ञानमण्डलस्य समन्वयनमपि कृतवती। संस्कृतविभागेन मित्स् ऑफ क्रिएशन इति पुस्तकस्य पुनः प्रकाशस्य कार्यमपि गृहीतम्। अचिरादेव पुस्तकस्य अस्य प्रकाशनं भविष्यति। विभागस्य छात्राः अपि संस्कृतभाषाध्ययने सुष्ठुरताः। अस्माकं विद्यार्थी प्रियांक गाला देवादपि गरीयसी इति आख्ये संस्कृतनाट्ये अभिनयं कृतवान्। तथा च कनक दोंदे, राजेश भयानी, वनिता साबळे एते विद्यार्थिनः सोमय्या विद्यापीठेन आयोजिते चर्चासत्रे आधुनिकसंस्कृतसाहित्यविषयम् अधिकृत्य शोधपत्राणि प्रस्तुतवन्तः। ते सर्वे प्रशंसार्हाः। संस्कृतविभागस्य कृते परममोदस्य तथा च अभिमानस्य विषयः यत् विभागात् उत्तीर्णाः छात्राः उज्ज्वलं यशः प्राप्नोति। श्रुति कानिटकर तस्याः श्रीमती चरित्रं महाकाव्यार्थं साहित्य अकादमी युवा पुरस्कारं सा प्राप्तवती। विभागतः तस्याः हार्दम् अभिनन्दनं। सर्वे छात्राः एवमेव यशशिखरं प्राप्नोतु इति शुभाशंसा। हर्षं जायते मे मनसि उद्घोषयितुं यत् संस्कृतविभागेन नूतनाः अभ्यासक्रमाः साधिताः, तेषां मान्यता अपि सम्पादिता च। भगवद्गीतायां पदविका तथा च योगशास्त्रम्, अर्थशास्त्रम्, आर्षमहाकाव्यपुराणम्, अभिजातसंस्कृतसाहित्यम् इत्यादिषु विषयेषु पदव्युत्तर अभ्यासक्रमाः आगामिवर्षतः प्रारब्धाः भविष्यन्ति। संस्कृतविभागवृक्षः एषः बहुशाखः बहुकुसुमपल्लवान्वितः भवेत् इति मनीषा एव प्रयोजनं नूतन अभ्यासक्रमाणाम्। I am extremely happy to announce that department has devised diploma in Bhagavad Gita and specialized master's courses in Arthashastra, Yoga Shastra, epics and Puranas and classical Sanskrit literature. All master's courses will be conducted from next academic year. शतशतकोटि शरत्पर्यन्तं प्रवहतात् संस्कृत मंदाकिनी इति मंगलकामनां कृत्वा अधुना विरमामि। नमो नमः। धन्यवादाः। प्रमुखातिथेः भाषणं श्रोतुं वयं सर्वे उत्सुकाः। अद्य कार्यक्रमस्य प्रमुखातिथिपदं भूषयन्ति माननीयः डॉक्टर रवीन्द्र मुळे महोदयः। प्रमुखातिथेः परिचयं दातुम् अहं विभागस्य सहयोगी प्राध्यापिका मान्यां डॉक्टर माधवी नरसाळे महोदयां प्रार्थये। अद्य अस्माकं महत् भाग्यं यत् प्रमुखातिथि महोदयाः मान्याः प्राध्यापक डॉक्टर श्री रवीन्द्र मुळे महाभागाः अस्मासु समुपस्थिताः। पुणे स्थितस्य सावित्रीबाई फुले पुणे विश्वविद्यालयस्य आश्रयेण संस्कृतप्रगत अध्ययनकेन्द्रस्य अत्र भवन्तः निदेशकरूपेण कार्यं कुर्वन्तः आसन्। तथैव महर्षि सान्दीपनी राष्ट्रीयवेदविद्याप्रतिष्ठानस्य अत्र भवन्तः उपाध्यक्षपदम् अलङ्कुर्वाणाः आसन्। वेदचिन्तनं, शुक्लयजुर्वेदस्वरविकृतिविचारः तथैव शुक्लयजुर्वेद इष्टिप्रयोगः एते प्रकल्पाः अत्र भवद्भिः पूर्णतां नीताः। 13 ग्रन्थानां लेखनं, 10 ग्रन्थानां सम्पादनम् अत्र भवद्भिः कृतम्। वेदानां पठनपद्धत्याः DVD अत्र भवतां नेतृत्वेन सिद्धाः आसन्। ईदृशाः प्रगल्भाः कार्यरताः कृतिशीलाः प्राध्यापक डॉक्टर रवीन्द्र मुळे वर्याः अस्माकं निमन्त्रणं स्वीकृत्य पुणेतः अत्र मुम्बै विश्वविद्यालये समुपस्थितः। तदर्थं वयं सर्वे मोदं तनुमः। इदानीम् अत्र भवतां विचारं श्रोतुम् आकुलितः वयं भवन्तः स्वविचारान् प्रकटयतु इति निवेदयामः। धन्यवादामि अतिविस्तरात्। वर्णानामर्थसङ्घानां रसानां छन्दसामपि मङ्गलानां च कर्तारौ वन्दे वाणी विनायकौ।
श्रौतयागे त्रयाणाम् अग्नीनां महत्वं विद्यते। अतएव अत्र त्रयः अग्नयः सन्ति। तेजोमयं स्वरूपं येषां यासांच अत्र, तर्हि अत्रस्थं यत् कार्यं विद्यते तत् यदा अवलोकितं श्रुतं तत् कार्यम् अग्निना एव सम्यक् भवितुं शक्यते इति सत्यम्। अत्र यत् कार्यं क्रियते तस्य परिचयः मया बहुवारं श्रुतः अपि, अनन्तरम् अद्यापि अत्र मया श्रुतं यत् यत् कार्यम् अत्र प्रचलति इति। आधुनिककाले संस्कृताध्ययनस्य दिक् कथं भवतु इति चिन्तनं कृत्वा अत्र आयोजनं कृतं विद्यते। साहाय्यं कथं वर्तते इति भिन्नः प्रश्नः, परं तथापि विघ्नैर्मुहुर्मुहुरपि प्रतिहन्यमानाः प्रारब्धम् उत्तमजनाः न परित्यजन्ति इति धिया एव अत्रस्थं कार्यं प्रचलति इति सत्यम्। अधुना सूत्रसञ्चालनं यया क्रियते सापि अत्रस्था विद्यार्थिनी एव वर्तते। अनन्तरं मेधा देशपाण्डे अस्याः अपि मम पूर्वः एव परिचयः आसीत्। अनन्तरम् अत्रस्थं यत् कार्यं याभिः क्रियते तासां सर्वासां परिचयः अपि पूर्वमेव मम वर्तते इति सत्यम्। अत्रस्थं कार्यम् अभिनन्दनार्हं विद्यते इति निश्चयेन वक्तुं शक्यते। मया बहुवारं चिन्तितं, या परम्परा वर्तते मुम्बै विद्यापीठस्य अस्य संस्कृतविभागस्य या परम्परा विद्यते तत्र भिन्नता वर्तते एव। संस्कृतस्य अध्ययनं कथं भाव्यम् इति धिया अस्य आयोजनं क्रियते। अद्य यः कार्यक्रमः वर्तते ऋतायनम् इति अनया संस्थया तथा च संस्कृतविभागद्वारा अस्य कार्यक्रमस्य आयोजनम् अभवत्। तर्हि एतदेव सत्यं, यतः ऋतायनम् इत्यस्य एव अर्थः वर्तते अयनं नाम तत्र गमनं। तर्हि तत्र गमनम् आवश्यकं सत्यं प्रति इति धिया अत्र यत् कार्यं भवद्भिः क्रियते। संस्कृतस्य महत्त्वं कथं वर्तते इति तु प्रतिपादनस्य आवश्यकता नास्ति इति अहं वदामि। अतः एव सर्वदा उच्यते तर्हि संस्कृते किं किं वर्तते इत्यस्य भाषणस्य आवश्यकता नास्ति, परं संस्कृतमाध्यमेन वक्तव्यं। भवन्तः सर्वे संस्कृतप्रेमिणः वर्तन्ते, अनन्तरम् अयम् अस्माकं परिवारः वर्तते इति सत्यम्। अनन्तरं वसुधैव कुटुम्बकं यथा उक्तं तथैव संस्कृतपरिवारः अस्मदीयः वर्तते। अत एव अत्रस्थं यद्यत् कार्यम् अस्ति तत् अस्माकं सर्वेषां वर्तते इति निश्चयेन वक्तुं शक्यते। संस्कृते किं किं वर्तते? अधुना अत्रस्थाः ये अभ्यासक्रमाः प्रचलन्ति तत्र तु अस्माभिः ज्ञातुं शक्यते किं किं वर्तते इति, परं संस्कृतं नाम किं? तर्हि तत्र एतद् वक्तव्यं, संस्कृतं नाम संस्कृतं किं? तर्हि संस्कृतस्य तत्र सम् उपसर्गः वर्तते, कृ धातुः विद्यते, तत्सर्वं भवतु संस्कारः। परं माननीयया भाटे महोदयया बहुवारम् उच्यते संस्कृतं नाम किं? तर्हि वयं विस्मरामः, संस्कृतम् एका भाषा विद्यते। अनन्तरं भाषया तर्हि तत्र संस्कृतभाषा वर्तते। मया चिन्त्यते, ह्यः एव सकाळवृत्तपत्रे एका वार्ता अस्ति। तत्र गूगल् मध्ये 1,00,000 मितानि वाक्यानि तत्र प्रविष्टानि विद्यन्ते। तत्र उक्तं लैटिन् माध्यमेन तत्र केवलं न्यूनाः एव सन्ति भाषकाः, परं तेषां व्यवस्था पूर्वमेव आसीत्, परं संस्कृतस्य कृते विलम्बः सञ्जातः।
अतः एव तत्र कार्यं किं किं कर्तुं शक्यते। आधुनिक या परिस्थितिः वर्तते तत्र तु भिन्नतया तस्य कार्यं करणीयं वर्तते। तर्हि एका इयं भाषा वर्तते, परं न केवलं भाषा अपि तु समृद्धा भाषा वर्तते। किं किं वर्तते यदि वयं चिन्तयामः तर्हि वाङ्मयदृष्ट्या अपि तत्र बहु कार्यं विद्यते। तन्त्रम् अधिकृत्यापि अत्र अध्ययनं प्रचलति, तत्र संशोधनकार्यम् अभवत्। अनन्तरम् आगमग्रन्थाः अपि विद्यन्ते, वेदाः अपि विद्यन्ते। अनन्तरं शास्त्र आधुनिककाले यथा वयं विज्ञानम् इति वदामः, भौतिकशास्त्रं, फिजिक्स्, केमिस्ट्री, तर्हि विषयान् अधिकृत्यापि नैके ग्रन्थाः वर्तन्ते। समृद्धम् इदं वाङ्मयं कथं वर्तते, यथा पस्पशाह्निके उक्तं नान्तं जगाम, अध्ययनं कर्तुं वयं प्रभवामः, परन्तु तदापि एकस्मिन् जन्मनि सर्वस्य अध्ययनं भवितुं न शक्यते। एतादृशं वाङ्मयं वयम् अध्यापकाः स्मः, परं यदि तत्र प्रश्नः क्रियते तर्हि सम्पूर्णस्य वेदस्य अध्ययनं सञ्जातं वा, तर्हि तथा वक्तुं न शक्यते। केवलम् अस्माकम् अभ्यासक्रमे ये ग्रन्थाः, यानि सूक्तानि विद्यन्ते तेषामेव अध्ययनम् अस्माकं भवति। अतः एव यथा अविमारकं नाम नाटकं वर्तते, तत् प्रसिद्धमस्ति, तर्हि तत्र विदूषकः तत्र बुभुक्षितः वर्तते, किमपि खादितुम् इच्छति। तत्र एका दासी आयाति, सा पृच्छति, एकम् अहं निमन्त्रयामि, यस्य अध्ययनं वर्तते, यस्य ज्ञानं वर्तते तं। तर्हि सः वदति, अहं सर्वं जानामि, सर्वं वाङ्मयं यद्वर्तते तत् जानामि। तदा दासी किं करोति, मुद्रिकां दर्शयति, तथा च वदति, अत्र किं लिखितं तद्वद। परम् अयं विदूषकः तु न किमपि ज्ञातुं प्रभवति। सः वदति, सर्वम् अहं जानामि, परम् एतद् अक्षरं मम पुस्तके नास्ति। म्हणजे या प्रकारची आमची अवस्था जी आहे, तर या सगळ्या याच्यामध्ये संस्कृतचं अध्ययन करत असताना आम्ही किती खोलवर जाऊ शकतो, कारण इतकं वाङ्मय अफाट समोर आहे। त्यातला एक जरी विषय घेतला तरी देखील आम्हाला पूर्ण जीवन त्याच्यामध्ये यापित करावं लागेल, इतकं सामर्थ्य जे आहे। फक्त हे सामर्थ्य आपण लक्षात घेणं अत्यंत गरजेचं आहे। संस्कृतच्या याच्यामध्ये म्हणजे ज्याप्रमाणे तो विदूषक म्हणतो की एतद अक्षरम मम पुस्तके, सगळं मी ओळखतो, परंतु हे मला मात्र माहिती नाही आहे, तादृशी एव अवस्था अस्माकं भवति। संस्कृतस्य अध्ययनं कथं वयं कर्तुं शक्नुमः, तर्हि धारारूपेण वाङ्मयं प्रचलति। अधुनापि अभिराजराजेन्द्रमिश्राः भवतु अथवा अन्यापि तत्र भवन्तु, सर्वे वाङ्मयनिर्मितिः अधुनापि प्रचलति, तर्हि तस्य अध्ययनं कर्तव्यं वर्तते। अनन्तरं संस्कृतं नाम भारतीयसंस्कृतेः आत्मा वर्तते इति तु सत्यमेव। यतः यदि वयं संस्कृतं दूरीकर्तुं यदि इच्छामः तर्हि तत्र किं भवेत्, तर्हि संस्कृतिविषये किमपि अध्ययनं कर्तुम् एव न प्रभवामः वयम्। अतः एव संस्कृतेः यदि अध्ययनं करणीयं चेत् तर्हि संस्कृतस्य अध्ययनं करणीयमेव इति सत्यं। भारतीयसंस्कृतेः यत् स्वरूपं वर्तते तत् स्वरूपं संस्कृत तत्र अधिष्ठानम् अस्ति। अतः एव भारतीयकला भवतु, संस्कृतिः भवतु, तत्त्वज्ञानं भवतु, दर्शनं भवतु, शास्त्रीयज्ञानं भवतु, भारतीयसंस्कृतेः तस्य मूलग्रन्थाः अत्र संस्कृते एव सन्ति इति निश्चितम्। अनन्तरं तत्र ज्ञानभाण्डारं वर्तते, तर्हि ज्ञानस्य निधिः अयम्। उपनिषदां चिन्तनं भवतु, भगवद्गीतायाः चिन्तनं भवतु, परह्यः एव एकः ग्रन्थः मत्समीपम् आगतः। तत्र
कर्मयोगं विषयम् अधिकृत्य तैः चिंतितं वर्तते. तर्हि कर्मयोगः भगवद्गीतायां कर्मयोगः भगवद्गीतेमध्ये कर्मयोग कसा आलेला आहे आणि इतर ग्रंथांमध्ये कसा आलेला आहे, म्हणजे कुराण असेल, बायबल असेल, तर यामध्ये कशा पद्धतीनं याचं चिंतन झालेलं आहे कर्मयोगाचं, तर या संबंधामध्ये तो ग्रंथ होता. आपल्याला कुणालाही, कारण आम्ही जो सर्वेषाम विरोधेन पूजा कर्म समारभे, आम्हाला कुणाचीही विरोध करायचा नाही आहे, परंतु आपलं तत्त्व जे आहे तर ते ओळखणं गरजेचं आहे. म्हणजे कर्मयोग हा सांगत असताना त्यामध्ये एक जी काही बैठक दिलेली आहे, त्याचं मूलभूत चिंतन जे दिलेलं आहे, तर ते चिंतन आपल्याला इतर याच्यामध्ये पाहता येणार नाही आहे. केवळ धर्मशास्त्र म्हणून, कर्मकांड म्हणून आपण कदाचित इतरांच्याकडे पाहू शकू, परंतु भगवद्गीतेमध्ये जो काही कर्मयोग आलेला आहे, तर त्या कर्मयोगाचं चिंतन जे आहे तर ते जर करायचं असेल तर त्यासाठी तदर्थम भगवद्गीतायाः एव अध्ययनं करणीयं वर्तते. अनन्तरम् उपनिषदामपि अध्ययनं तथा एव भाव्यं. यदि एतादृशं वयं तर्हि तत्त्वज्ञानविषयम् अधिकृत्यापि भारतीयसंस्कृत्यां यत् चिन्तनं सञ्जातं तद् अन्यत्र कुत्रापि नास्ति. अतः एव यत् स्वरूपम् अस्मदीयं वर्तते, तू कोण आहेस, तुझं काय स्वरूप आहे, म्हणजे हे सगळं स्वरूप जर आम्ही जाणलं तर त्यावेळेस आम्ही त्यांचा विश्वास जो आहे तर तो निर्माण आम्हाला होऊ शकेल. म्हणजे पहिली गोष्ट जी आहे तर एक फार मोठी गोष्ट आहे, याचा आता बाकी संबंध जो आहे तर व्यावहारिक पातळीवर कसा लावायचा तर तो एक वेगळा प्रश्न आहे. परंतु त्या व्यावहारिक पातळी, कारण परवाच विद्यापीठामध्ये रजिस्ट्रार आमचे त्यांच्याशी बोलणं चाललेलं होतं, तर इतर विषय असतील, इंजिनिअरिंगचे असतील किंवा इतरही असतील, परंतु त्यांच्याकडनं पैसा भरपूर मिळत असेल, परंतु जो आमचा निधी जो आहे तर तस्यापि चिंतनं निश्चयेन आवश्यकम् इति वयं वक्तुं शक्नुमः. एतादृशं सामर्थ्यम् अत्र वर्तते. तर्हि केवलं कंठस्थीकरणम् एव नास्ति, परं तत्र यः निधिः वर्तते, यतः स्थाणुरयं भारहारः किलाभूत् अधीत्य वेदं यो न विजानाति अर्थं वेदानाम् अध्ययनं कर्तव्यं, तथा च तत्र यद् ज्ञानं वर्तते, अर्थः यः वर्तते, तस्यापि अनुसन्धानम् अस्माभिः कर्तव्यम् इति अत्र एतद् उक्तं वर्तते. वेदेषु संस्कृतसाहित्ये च यत् ज्ञानं निहितं तस्य प्रकटीकरणम् अपि आवश्यकम्. अतः एव यथा मया पूर्वमेव उक्तं, पस्पशाह्निकग्रन्थे यथा उक्तम्, एकः शब्दः सम्यक् ज्ञातः स्वर्गे लोके कामधुक् भवति. कामधेनुप्रमाणे तो शब्द बनतो, कारण त्याचं व्यवस्थित ज्ञान जे आहे तर ते आम्हाला झालं पाहिजे. या सगळ्या शब्दांच्या निर्मिती ज्या आहेत, म्हणजे जे काही मराठी वाङ्मय असेल, भारतीय भाषा ज्या आहेत, तर त्या भारतीय भाषांच्या मध्ये देखील जे शब्द आहेत तर त्यांचा जर अर्थ आपल्याला पाहायचा असेल तर संस्कृतच्या ज्या व्युत्पत्ती आहेत, निर्मिती सामर्थ्यं, शब्दानां निर्मिती सामर्थ्यं यद्वर्तते तत् संस्कृते बहु अस्त्येव. यथा नदी अयं शब्दः तस्य को अर्थः, सरित् इति अयं शब्दः वर्तते. नदी कृते बहवः शब्दाः तत्र वर्तन्ते, परं प्रत्येकस्य शब्दस्य भिन्नः अर्थः वर्तते. तत्र किमपि चिन्तनं वर्तते. यथा सरित् इति वदामः तर्हि सृ धातुः वर्तते, पुरतः गच्छति, अत एव सरित् इति अयं शब्दः तत्र प्रयुज्यते. नदी, किमर्थं नदी अयं शब्दः, तर्हि नद धातुः तत्र वर्तते, तत्र ध्वनिः वर्तते, अत एव नदी शब्दः तत्र प्रयुक्तः. एतादृशः सूर्यः, सूर्यः किमर्थं सूर्यः, तर्हि तत्रापि सु नाम प्रेरणां ददाति. यः प्रेरणां ददाति सः एव सूर्यः भवितुम् अर्हति. अतः एव शब्दानां ज्ञानं यदि भाव्यं तर्हि संस्कृतस्य अध्ययनं तदर्थमपि अत्यन्तम् आवश्यकं वर्तते. तर्हि जीवने शब्दं श्रुत्वा अर्थज्ञानं, केवलम् अर्थज्ञानम् एव न पर्याप्तं. यथा उपनिषदामपि अर्थज्ञानं भवति, उपनिषदः अर्थं वयं ज्ञातुं प्रभवामः, परं तत्र तस्य अनुभूतिः अपि आवश्यकी वर्तते. एतादृशं चिन्तनं तत्र आवश्यकम् इति निश्चयेन वक्तुं शक्यते. शब्दनिर्मितिसामर्थ्यं वर्तते संस्कृते. अनन्तरं पारिभाषिकशब्दानामपि यतः मया चिन्त्यते, सोमय्या विश्वविद्यालये एव, सोमय्या विद्यालये एव तत्र एकः ग्रन्थः प्रकाशितः, याः तत्र आग्नेयाशिया तत्रस्थाः ये शब्दाः वर्तन्ते ते
तर्हि शब्दकोशः परं ते तेषां शब्दानां तथा च संस्कृतस्य कथं साम्यं विद्यते इति तत्र प्रतिपादितम्। उपसर्गेण अर्थः भिन्नः भवति। कथं प्रहाराहार संहार विहार परिहारवत्, तर्हि तत्र उपाहार तथा च उपहार इति शब्दयोः मध्ये को भेदः? यदि वयं भक्षणार्थं गच्छामः तर्हि तत्र यदि उच्यते उपहारः तर्हि उपाहार उप तथा च आ यदि स्यात् तर्हि उपाहारः एव तत्र शब्दः योग्यः। तर्हि उपसर्गेण तत्र अर्थभिन्नता वर्तते एव। तर्हि श्रीलङ्का, जावा, सुमात्रा, कम्बोडिया, वियेट्नाम्, इण्डोनेशिया इत्यत्र याः भाषाः सन्ति तेषां तत्रस्थानां शब्दानां संस्कृतस्य कथं साम्यं वर्तते, यदि तस्य चिन्तनं वयं कुर्मः तर्हि संस्कृतस्य महत्त्वं वयं ज्ञातुं शक्नुमः। मया पूर्वमेव उक्तं विपुलं वाङ्मयम् एकैकस्य यथा भवद्भिः अत्र अभ्यासक्रमाः ये तत्र निर्दिष्टाः वर्तन्ते, तत्रस्थ एतस्य आयुर्वेदस्य वर्तते, गणितशास्त्रं वर्तते, राज्यशास्त्रम्, अनन्तरं साहित्यशास्त्रम्, अलङ्कारशास्त्रं, सङ्गीतशास्त्रम्, एतेषां ग्रन्थानां मूलग्रन्थाः संस्कृते एव वर्तन्ते। इत्येतानि शास्त्राणि संस्कृते विद्यन्ते। शास्त्रप्रतिपादकाः चरकसंहिता, लीलावती इत्यादयः ग्रन्थाः अपि वर्तन्ते। अनन्तरं संस्कृतं नाम विज्ञानं, अस्य स्वतन्त्ररूपेण चिन्तनं भवितुं शक्यते। मया तु केवलम् एकमेव उदाहरणं दत्वा अत्र विरम्यते, यतः या सृष्टिः वर्तते अधुना ब्रह्माण्डं यद् वर्तते तस्य प्रतिपादनं कथं कर्तुं शक्यते? अणोरणीयान् महतो महीयान् इति कल्पना अत्र अस्ति। अनन्तरं तस्माद् वा एतस्माद् आत्मनः आकाशः सम्भूतः, आकाशात् वायुः, वायोः अग्निः, अग्नेः आपः, अद्भ्यः पृथिव्याः औषधयः। तर्हि सृष्टिनिर्मितिः कथं अभवत् इति एव अस्मिन् मन्त्रे प्रतिपादितं। मया तु चिन्त्यते सूक्ष्म तत्त्वतः अत्र स्थूलतत्त्वं यावत् यथा सृष्टिनिर्मितिः अभवत् तस्य चिन्तनम् अत्र कर्तुं शक्नुमः। ईशावास्यमिदं सर्वं यत्किञ्च जगत्यां जगत् सर्वत्र चैतन्यमेवास्ति इति अयं सिद्धान्तः अपि महत्त्वपूर्णः आधुनिककाले अपि वर्तते। अनन्तरम् अन्यानि अपि शास्त्राणि बहूनि सन्ति, तेषां चिन्तनं स्वतन्त्रतया भाव्यमेव। यथा उपनिषदि एव आगतन्नु तर्हि तत्र एका भृगुर्वै भृगुः अनन्तरं श्वेतकेतुः तथा च आरुणिः, एकेन विज्ञातेन सर्वं विज्ञातं भवति तद् विजिज्ञासस्व। तर त्यामध्ये वडाच्या झाडाचं जे काही फळ जे आहे तर ते फोडायला सांगतो आणि त्यात काय तुला दिसतंय तर त्याच्यात लहान लहान कण आणखी देखील दिसत आहेत, तर ते फोड, त्यामध्ये तुला काय दिसतंय तर त्यात तो म्हणतो की काहीच दिसत नाही आहे। तर त्यावेळेस उपदेश केला आरुणीने की जे दिसत नाही आहे तर त्याच्यामध्येच हा प्रचंड वटवृक्ष जो आहे तर तो सामावलेला आहे। म्हणजे अव्यक्तामध्ये कसं व्यक्त रूप जे आहे तस्य प्रतिपादनम् अस्यां कथायां कृतं वर्तते। तर्हि एतादृशाः बहवः विषयाः सन्ति, तेषां चिन्तनं, संस्कृतस्य चिन्तनम् अतीव आवश्यकं। भवन्तः सर्वे भाग्यशालिनः। किमर्थं तर्हि तत्र अस्माकं बहूनां जन्मनाम् अन्ते ज्ञानवान् मां प्रपद्यते, तर्हि अस्माकं भागधेयं संस्कृतस्य अध्ययनं कर्तुं वयम् अत्र समर्थाः, तथा च कर्तुं वयं प्रयतामहे। अतः एव भवन्तः सर्वे धन्यवादार्हाः, तथा च ये अध्यापकाः सन्ति ते अपि धन्यवादार्हाः। अहम् अत्र आहूतः, अतः सर्वेभ्यः धन्यवादान् वितीर्य विरमामि। नमो नमः। सुबोधं भाषणं खलु, धन्यवादाः। अस्माकं संस्कृतदिनस्य अपरं वैशिष्ट्यम् अस्ति वार्षिकपारितोषिकवितरणसमारम्भः। संस्कृतविभागस्य एषः विशेषः अस्ति। अयं विभागः विविधविषयान् अधिकृत्य प्रमाणपत्र अभ्यासक्रमाणाम् आयोजनं प्रतिवर्षं करोति।
यथा संस्कृतज्ञानार्थं सर्टिफिकेट् डिप्लोमा तथा च एड्वान्स् डिप्लोमा कक्षाः सन्ति। विभागे प्रचलितं मिथकानाम् अध्ययनं तु प्रसिद्धम् एव। मैथालजि इति विषयम् अधिकृत्य विभागः PG डिप्लोमा तथा एड्वान्स् डिप्लोमा इत्ययोः आयोजनं करोति। हस्तलिखितशास्त्रस्य तथा च भक्ति इति विषयस्य प्रमाणपत्र अभ्यासक्रमः विभागे प्रचलति। प्रतिवर्षं बहवः छात्राः प्रवेशं गृहीत्वा ज्ञानं सम्पादयन्ति। अस्माकं कृते प्रत्येकः छात्रः महत्त्वपूर्णः उल्लेखनीयः च, किन्तु ये छात्राः अधिकान् गुणान् प्राप्य उत्तीर्णाः जाताः ते सम्मानार्हाः खलु। अतः तेषां सत्कारः पारितोषिकं दत्त्वा क्रियते। पारितोषिकवितरणसमारम्भस्य निवेदनं कर्तुम् अहम् अपूर्वा काळे महोदयां प्रार्थये। Department of Sanskrit, University of Mumbai, I welcome you all. We have gathered here to celebrate our achievements from the past academic year. It is our great honor and pleasure to appreciate and reward the hard work as well as the performance of the students who have made us all proud. Let's celebrate their success and return home inspired. We are all set to commence the annual prize distribution ceremony for the year 2021-22. Now, since it's the time we acknowledge the talent of our students, I request our chief guest, Sir Dr. Ravindra Mule, to present the awards. First, I would like to call PhD holders, Dr. Shriram Iyer. His research topic is on Shri Muthuswami Dikshita Charitam Mahakavya, a critical study. Okay. Our next PhD holder is Dr. Nisha Patil. Her research topic is on application of the principle of Vikalpa and Bhanga in selected Sanskrit treatises. Dr. Shriram Iyer. He is Dr. Shriram Iyer. His research topic is on Shri Muthuswami Dikshita Charitam Mahakavya, a critical study. Our next PhD holder is Dr. Rahul Artekar. His research topic is Interpreting Kama Shastra and Ayurvedic Perspective. Our next PhD holder is Dr. Prasad Akolkar. His research topic is on Manasa Vijnana, Ayurvedic concept of mind and its science with special reference to the text of Ashtanga Hridaya of Vagbhata. On behalf of him, his mother is receiving the award. I congratulate and appreciate the PhD holders and their families who have put faith and hope on them. Now moving towards the next awards, certificate course in Sanskrit. First rank is Pandya Upagna.
Second rank, Kelkar Shakvari. Diploma course in Sanskrit, first rank, Gupta Rajani. Big round of applause. Second rank, Potnis Rashmi. As well as Yesambare Shweta. Advanced Diploma in Sanskrit, first rank goes to Hima Rao. Second rank, Pujari Supriya. PG Diploma in Comparative Mythology, first rank goes to Joshi Poonam. Second rank, Mahajan Bhushan. Second rank, Mahajan Bhushan. Also, Parab Vinayak. PG Diploma in Mysticism, first rank goes to HR Dilip. Second rank goes to Doshi Manisha. Advanced PG Diploma in Mysticism, first rank goes to Sheikh Muhammad Arif. Not it. Second rank, Bhosle Manasi. As well as Shah Veerbala. Big round of applause, please. Diploma in Manuscriptology, first rank goes to Kulkarni Nilesh. Second rank goes to Bhuvad Tushar. Certificate course in Bhakti Literature, first rank goes to Bhandarkar Meenakshi. Second rank, Madhavan Ganeshan. Certificate course in Prakrut, first rank Jhaveri Prerana. Second rank Shah Darshana. Our PhD holder Dr. Prasad Akolkar is here. I request Prasad Akolkar sir to come on the stage. His research topic is on Manasa Vijnana, Ayurvedic concept of mind and its science, with the special reference to the text of Ashtanga Hridaya of Vagbhata.
Today, I feel very privileged and honored to stand here in front of you all and acknowledge the achievements of our brilliant students who have made both the department and their family proud. I request all the award winners to meet Professor Ajay Pense after this ceremony. And now, I would like to call Mandavi Chowdhury and hand over the mic for further conduction of the program. Thank you. बहुशः धन्यवादाः तथा च पारितोषिकप्राप्तछात्राणाम् अभिनन्दनानि. I would like to call Shruti Kanetkar. She has won Sahitya Academy Yuva Puraskar 2022 for Srimati Charitram. Shruti, we would like to hear a few words from you. नमो नमः सर्वेभ्यः. अहम् अत्यन्तम् आनन्दम् अनुभवामि, विशेषतः द्विगुणितम् आनन्दम् अनुभवामि यदद्य अहं मम मातृसंस्थया मम अध्ययनस्थलेन स्वयम् एवं पुरस्कृता अस्मि. अहम् आत्मानं द्वितीयवारं पुरस्कृतमद्य मन्ये यद् मम सर्वाः आचार्याः अत्र उपस्थाय मां सत्कुर्वन्ति. I will not take much time because I have already delivered a lecture just 2 days ago and I have already told about the book Srimati Charitram, its topic, and as you all know, that is the biography of Sri Radha. I will like to note here that I have brought some copies of the book and they are available at the back side on the book stall. Whoever want to take it, please go there and ask for it. If the copies are a little less, you may contact me through the email ID which I have given there. And I hope you will read it, like it, and tell me whether it is good and give me some advice on how to improve it. So thanks a lot everyone. Thanks a lot madam. Dhanyawadaha. I would like to call Dr. Rahul Artekar to speak few words. Namo Nama. Actually, it's a very emotional moment. My journey with Sanskrit department is since 1994. My background is not Sanskrit. Now I cannot say that, but that time it was not. Only one point which I can share. Even if you are an engineer, even if you are anybody for that matter, apart from any Sanskrit background, this is the place where you can create yourself, not the career, but you yourself. I was lucky enough to see the Dr. Dange madam, and many a times I used to imagine if I want to see Sanskrit herself, then that was the darshan which I got. You know, when you enter in her cabin, absolutely all the time I used to feel this is exactly what the Sanskrit language is. And then I was lucky to have Dr. Mahulikar madam, Dr. Vaidya madam, Madhavi madam as well. So it's a very good journey which I have traveled through for last 25 years. This is my second PhD. My first PhD was on Vastu Shastra. And the second PhD which I finished, which is on the Ayurveda and Kama Shastra as such. The idea throughout the life which I had, how I can bring, how I can little bit contribute the ancient Indian science which is deciphered in Sanskrit language to the mass, to the audience, to the extent possible. Being an engineering background, always the science and the maths is my love, and I just want to share that what Sir has also mentioned in the beginning, that there is a lot of literature which is available in Sanskrit, but if we all start looking at more from the science and the engineering and the technology perspective, I think that's a time has arrived. Thank you very much. I would like to call Dr. Sriram Iyer on the stage to speak few words. Namaskaram to all.
I shouldn't be speaking here amidst all the stalwarts sitting here. Nevertheless, I'm overcome with a sense of gratitude and feel blessed that I've been honored by the great chief guest who has come to grace our occasion. And this Department of Sanskrit is not less than a temple of Goddess Sharadamba. I have been associated with the department as a student, as a PhD student, student for MA, as a PhD student, and also as a visiting faculty. And in all the capacities, the experience has always been a fulfilling one. And as you all know, must have seen in the board, that the department has been headed by the greatest names in the field of Sanskrit and Indology. And we are fortunate to be associated with this department, and it is purely the grace of the Mother Goddess that the legacy of these stalwarts is still being continued, and I hope that the same continues in the years to come, and the department works for Samskrita and Bharatiya Samskriti. Thank you. Now I would like to call Dr. Prasad Akolkar on the stage to speak few words. नमस्सर्वेभ्यः नमो नमः. मूळचा मी जसं सगळ्यांच्याच बाबतीत होतं तसा मूळचा काही मी संस्कृतचा विद्यार्थी नाही. मूळचा मी आयुर्वेदाचा विद्यार्थी आहे आणि आयुर्वेदाचं माध्यम संस्कृत असल्यामुळे संस्कृतच्या प्रेमात पडून आयुर्वेदात ग्रॅज्युएशन झाल्यानंतर मी MA करायला विद्यापीठात आपल्या विभागात आलो आणि मग या विभागाचा झालो. इतका या विभागाचा झालो की मी माझ्या स्वतःच्या आयुर्वेद फॅकल्टीमधनं मास्टर्स करायच्याऐवजी इकडनं MA केल्यानंतर काही वर्षांनी जेव्हा आपल्याकडे PhD एंट्रन्स सुरू झाली त्यावेळेला पहिला विद्यार्थी मी पण होतो त्या बॅचमधला आणि त्यामधनं मी PhDला ॲडमिशन घेतली. त्यानंतर माऊलीकर मॅडमनी ॲक्च्युली मला इन्सिस्ट केलं की नाही तू PhD केलं पाहिजेस आणि त्यांच्या सांगण्यावरनं मी PhDला ॲडमिशन घेतली. मला देशपांडे मॅडम गाईड म्हणून मिळाल्या. थ्रूआउट MA पासून नरसाळे मॅडम, माऊलीकर मॅडम, वैद्य मॅडम, रिसबूड मॅडम या सगळ्यांच्या मार्गदर्शनाखाली जेव्हा माझं मास्टर्स झालं तेव्हा मी ठरवलेलं की जर PhD करायची असेल तर मला माझ्या ग्रंथांच्या संबंधाने करायचे जे माझे आयुर्वेदाचे ग्रंथ आहेत आणि त्यातही थोडासा फिलॉसॉफिकल आवडीचा भाग असल्यामुळे मानसशास्त्र हा विषय मी अभ्यासासाठी निवडला आणि भारतीय मानसशास्त्र असा काही जो एखादा विषय आहे त्या विषयाच्याबद्दल जी आत्तापर्यंत माहिती तेवढी उपलब्ध नव्हती त्या विषयामध्ये PhDचा अभ्यास करून मी देशपांडे मॅडम, परिणिता देशपांडे मॅडम ज्या माझ्या गाईड आहेत त्यांच्या मार्गदर्शनाखाली प्रबंध लिहिला आणि कोरोना काळामध्ये जसे सगळ्यांच्या अडचणी झाल्या तशा माझ्याही अडचणी झाल्या आणि साधारण सबमिशननंतर 1-1.5 वर्षाने परीक्षा झाली. ती आपल्या विभागाची पहिली ओपन डिफेन्स होती आणि त्यामध्ये मी यशस्वी होऊन मला PhDची पदवी देण्यात आली. आणि आज ज्या विभागावरती मी एवढं प्रेम केलं त्या विभागाने PhD मिळाल्याबद्दल माझा हा जो सत्कार आयोजित केला आहे त्याबद्दल मला अत्यंत आनंद झाला आणि त्या सत्काराला मी उभा राहून इथे तुमच्याशी काही संवाद साधू शकतोय याच्याबद्दल मला अत्यंत आनंद आहे आणि मी या सत्काराबद्दल माझ्या संपूर्ण विभागाचा अत्यंत आभारी आहे आणि माझ्या सगळ्या गुरुजनांच्या ऋणाखाली राहून मी त्यांचे आणि माझे 4 शब्द ऐकून घेतल्याबद्दल तुम्हा सर्वांचे आभार मानतो. नमस्कार. I request all of the award winners to meet Professor Ajay Pense after this ceremony. And now I will hand over my mic to Mandvi Chaudhary. बहुशः धन्यवादाः तथा च पारितोषिकप्राप्तछात्राणाम् अभिनन्दनानि. नमो नमः. अहं माण्डवी चौधरी पुनरेकवारम् अस्मिन् कार्यक्रमे सर्वेषां स्वागतं व्याहरामि. संस्कृतदिनस्य कार्यक्रमः विभागस्य छात्राणां सहभागेन विना अपूर्णः एव. विभागे ये छात्राः सन्ति ते न केवलं संस्कृतं पठन्ति अपि तु विविधकलासु ते पारङ्गताः सन्ति. तैः एव नियोजनं कृतम् अस्ति
सांस्कृतिककार्यक्रमस्य। अधुना भवन्तः सर्वे सांस्कृतिककार्यक्रमस्य आस्वादं गृह्णातु। अधुना एकपात्रीप्रयोगस्य सादरीकरणार्थम् आगच्छति अस्माकं MA प्रथमवर्षस्य छात्रः चैतन्यः जोशी। तालीवादनं कृत्वा तस्य स्वागतं करोतु, उत्साहं वर्धयतु च। एकपात्रीप्रयोगस्य सादरीकरणार्थम् आगच्छति अस्माकं MA प्रथमवर्षस्य छात्रः चैतन्यः जोशी। तालीवादनं कृत्वा तस्य स्वागतं करोतु, उत्साहं वर्धयतु च। नमो नमः। मम नाम चैतन्य पंकज जोशी। यह नाटक शूद्रक के द्वारा लिखित मृच्छकटिकम इस प्रकरण प्रकार के नाटक से 5वें अंक से उद्धृत किया गया है, जहाँ पर नायिका वसंत सेना नायक चारुदत्त से मिलने आती है और उससे पहले विदूषक और कुंभिलक चेत के बीच में जो संवाद है वही मैं प्रस्तुत करने जा रहा हूँ। रे कुंभिलक, प्रवेश प्रवेश, स्वागतम ते। आर्य वंदे। अरे कस्मिन् त्वमी दृश्ये दूरदिने अंधकारे आगतः? अरे एषा सा का? एषा का? अरे एषा सा किमिदानीं दास्यापुत्रः दुर्भिक्षकाले वृद्धरङ्क एव ऊर्ध्वकं श्वासायसे एषा सा इति। अरे त्वमपि इदानीम् इन्द्रमुखका मुख एव षष्ठु किमुपासयसे का इति। तत् कथय। भवतु, अहं भणिष्यामि। अरे प्रश्नं ते दास्यामि। अहं ते मुण्डे पादं दास्यामि। अरे जानाहि तावत् तेन हि कस्मिन् काले आम्राः मुकुलयन्ति। अरे दास्यपुत्र ग्रीष्मे एव। अरे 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 नहीं नहीं, किमिदानीम् अत्र कथयिष्यामि। भवतु, चारुदत्तं गत्वा प्रक्ष्यामि एव। रे मूर्धकं तिष्ठ। भो वयस्य कस्मिन् काले आम्राः मुकुलयन्ति? रे मूर्ख, वसन्ते। किं? मूर्ख वसन्ते। अरे द्वितीयं ते प्रश्नं दास्यामि। सुसमृद्धानां ग्रामाणां का रक्षां करोति? अरे रथ्या। अरे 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 नहीं नहीं, भवतु, संशये पतितोऽस्मि। भवतु, चारुदत्तं पुनरपि प्रक्ष्यामि। वयस्य सेना। अरे मूर्ख, दास्यपुत्र सेना। अरे द्वे अपि एकस्मिन् कृत्वा शीघ्रं भण। सेना वसन्ते। ननु परिवर्त्य भण। सेना वसन्ते। अरे मूर्ख बटुका, पदे परिवर्त्य। पदे परिवर्त्य एव। सेना वसन्ते। अरे मूर्ख, अक्षरपदे परिवर्त्य। वसंत सेना, एषा सा आगता। धन्यवाद। बहु उत्तमं चैतन्य, धन्यवादाः। अधुना तालिकावादनैः स्वागतं करोतु अस्माकं प्रथमवर्षस्य छात्रा अक्षता बिवलकरः इत्यस्याः। अहमेकं गीतं गायामि। यमुना पुलिने क्रीडति श्यामहोलायां, यमुना पुलिने क्रीडति श्यामहोलायां, इतो याति राधा, इतो याति राधा, सखीभिः सह तत आयाति
सबलराम होलायां यमुना पुलिने क्रीडति श्यामहोलायां यमुना पुलिने क्रीडति श्यामहोलायां सुन्दरकरधृतसाभ्रगुलालः कुङ्कुमकेशररञ्जितभालः सुन्दरकरधृतसाभ्रगुलालः कुङ्कुमकेशररञ्जितभालः युवतिजनैः सहितो गोपालः जयति जयति राधे श्यामहोलायां यमुना पुलिने क्रीडति श्यामहोलायां यमुना पुलिने क्रीडति श्यामहोलायां पीतवसनधारी वनमाली राधायाः शाटी हरताली हो पीतवसनधारी वनमाली राधायाः शाटी हरताली चलति द्वयोः तुल्यापि च काली वर्षति आनन्दग्रामो होलायां यमुना पुलिने क्रीडति श्यामहोलायाम् इतो याति राधा इतो याति राधा सखीभिः सह तत आयाति सबलरामहोलायां यमुना पुलिने क्रीडति श्यामहोलायां यमुना पुलिने क्रीडति श्यामहोलायां यमुना पुलिने क्रीडति श्यामहोलायां। धन्यवादः। सुश्राव्यं सुमधुरं खलु मम सख्याः अक्षतायाः गायनं। धन्यवादः। अधुना नृत्यसादरीकरणार्थं प्रार्थये MA द्वितीयवर्षस्य छात्रां श्रुतिं तथा च PhD पदवीछात्रां कनकवल्लीम्। अद्य संस्कृतदिनमहोत्सवे भक्तिनृत्यार्पणं कुर्वः। आदौ भवति गणेशवन्दना, तदनन्तरं देवीस्तुतिश्च। आदिशङ्कराचार्येण विरचितेन महागणेशपञ्चरत्नस्तोत्रेण प्रारम्भं कुर्वः। तत्पश्चात् हरिकेशनल्लूर् मुत्तय्या भागवतर् इत्यनेन वाग्गेयकारेण विरचितं संस्कृतकीर्तनं प्रस्तूयते। गीते अस्मिन् महिषासुरमर्दिन्याः आराधनं भवति। मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावतं सकं विलासिलोकरक्षकं मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावतं सकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते भदैत्यकं गताशुभाशुनाशकं नमामि तं विनायकम्। अनायकैकनायकं विनाशिते भदैत्यकं गताशुभाशुनाशकं नमामि तं विनायकम्।
समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं लरेतरोदरं वरं वरे भवक्त्रमक्षरं समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं लरेतरोदरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतं नमस्करोमि भास्वरम् नमस्करोमि भास्वरम् अकिञ्चनातिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणम् अकिञ्चनातिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपालदानवारणं भजे पुराणवारणम् भजे पुराणवारणम् नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तरीरमन्तराय ग्रन्थरं नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तरीरमन्तराय ग्रन्थरं कृतान्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततं कृतान्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततम् सारसमुखे सकल भाग्यते श्रीचामुण्डेश्वरी सारसमुखे सकल भाग्यते श्रीचामुण्डेश्वरी सारसमुखे सकल भाग्यते ईश्वरी सारसमुखी सकल
नयनाकर्षकं खलु भवत्योः नृत्यकलापः। धन्यवादाः। अधुना एकपात्रीप्रयोगस्य सादरीकरणार्थम् आगच्छति अस्माकं MA प्रथमवर्षस्य छात्रः प्रद्युम्नः शर्मा। तालिवादनं कृत्वा तस्य उत्साहं वर्धयतु। नमो नमः। तिष्ठतु तावत्, तिष्ठतु तावत्। किम् अभवत्? क्षम्यतां, बहु वक्तुं न शक्नोमि। अहम् एकस्मिन् सङ्ग्रहालये अस्मि। आम् आम्, अद्य अहं कार्यालयं न गतवान्। न चिन्ता मास्तु, स्वस्थोऽस्मि। केवलं मम दैनन्दिनकार्यक्रमात् परिवर्तनम् इच्छामि स्म। अयम् एकः आधुनिककलासङ्ग्रहालयः। आङ्ग्लभाषायाम् अस्य नाम म्यूजियम् आफ् काण्टेम्पररी आर्ट्। श्रूयताम् अधुना एतत् आह्वानं समाप्तं करणीयम्, अन्यथा कश्चन मां चेतयिष्यति, बहिर्वाक्षेप्स्यति। सायंकाले भवतः सह वार्तालापं करिष्ये। निरर्थका वार्ता। मौनं कारयामि। अधुना अग्रिमकक्षः कक्षसङ्ख्या 5 अत्र। इदं किम्? अत्र तु किमपि नास्ति, शून्यम्। किम् एषैव कला? तथैव भवितुम् अभिप्रेतं मन्ये। किं मां तद् वक्तुं प्रेरयति न जानामि, किन्तु ते तावन्तः वैधेयः न स्युः, अन्यथा वयमेव स्यामः। अस्ति काचित् शिलापट्टिका अत्र। नास्ति। कदाचित् ते अस्मिन् कक्षे किमपि स्थापयितुं विस्मृतवन्तः। कदाचित् कापि प्रतिमा, चित्रपेटिका वा कस्मिंश्चित् कार्यालये उपविष्टा विस्मृता च सम्भवति। कदाचित् एषः कक्षः केवलं मम कृते एव निर्मितोऽस्ति, यस्मादहम् एकाकी भवितुं शक्नोमि। कदाचित् अहमेव कला न वा? किमर्थं न? नटराजः, गांधी महाभागः, ब्रूस ली। गंभीरोऽस्मि। किमस्य प्रयोजनं? किमपि न। अद्यत्वे तु किमपि कला भवति। कलाविषये अधिकं न जानामि,
किन्तु आधुनिककला बहुधा विचित्रा भवति, प्रायः मम अवगमनात् परमस्ति। अतः अहमपि कला किमर्थं न? किं मया अन्या मुद्रा दातव्या? का मुद्रा? न, किञ्चित् अन्यं करणीयं। किम्? नर्तितुं कामोऽस्मि। नृत्यमपि कला न वा? तन् मां रोचते। अहं नर्तनं विस्मृतवान्। विगतपरः 30 वर्षाणि यावत् 40 वा अहं कदापि नृत्यं न कृतवान्। अधुना 60 वर्षीयः बहु वृद्धोऽस्मि नृत्यं पुनः शिक्षितुं। किन्तु तर्हि किम्? अहं यत् कर्तुम् इच्छामि तत् कर्तुं शक्नोमि, यतोहि अहमेव अत्र एकाकी अस्मि। अयं कक्षः मह्यमेव प्रतीयते। अतः नृत्यं संगीतम् अपेक्षते। संगीतम् अपेक्षते। I could have danced all night, I could have danced all night, and still have begged for more. I could have spread my wings and done 1,000 things I've never done before. I'll never know what made it so exciting. Why all at once my heart took flight. I only know when he began to dance with me, I could have danced all night. किम् एतत् सम्यक् अभिभूयते? आहा, मधुरं, रमणीयं। धन्यवादाः। शोभनम्। एकदा पुनः। किं? किं ब्रवीषि? पुनर्वद। सः कथयति, उष्ट्राणां विवाहेषु गीतं गायन्ति गर्दभाः, परस्परं प्रशंसन्ति अहो रूपम्, अहो ध्वनिः। मूर्खः, अत्र तु अहं स्वयमेव प्रशंसामि। अहो नृत्यम्, अहो प्रदर्शनम्। अधुना किम्? एका युवती आयाति। अहं प्राचीन ग्रीस देशस्य प्रतिमा एव अभिनयं करोमि। सा गता। प्रतीयते यत् सा विश्वसिति स्म यदहं परमार्थतः प्रतिमा एव अस्मि। सा युवती सुन्दरी अस्ति न वा? कदाचित् 25 वर्षीया स्यात्। सा मां मम पुत्र्याः स्मरणमदात्।
परमार्थतः तु अयं कक्षः ममैकाकित्वेन मम बाल्यकालस्य मम यौवनस्य च स्मरणमदात्। अहं दुर्मनायमानः चिन्तायुक्तश्च अभूवं मम कार्येण मम उत्तरदायित्वैश्च सर्वदा परिपक्वः पुरुषः भवितुम् अपेक्षितः इति श्रान्तः अभूवम्। अनेन कारणेन अत्र आगतवान्। मदन्तः बालकभावः युवाभावश्च लुप्तप्रायः आस्ताम्। किन्तु अद्य अत्र एकदा पुनः अहं सः बालकः सः युवा अभूवम्। अधुना सुखं सोत्साहं च अनुभवामि। मिशन अकम्प्लिश्ड। कथं तत् संस्कृते कथितव्यं? श्वः श्री अजय पेण्से महाभागं प्रक्ष्यामि। जानामि। कार्यं सिद्धम्। अधुना मया इतः गन्तव्यम्। अन्यः कोऽपि अत्र आयाति तत्पूर्वं पश्यतु, अधुना ते किञ्चित् अत्र आनयन्ति, कदाचित् अस्मिन् कक्षे स्थापयितुं, किन्तु अहं यामि। स्मारयति भरतः? शुभं भवतु सर्वेभ्यः। थैंक यू। सुन्दरं, बहु सुन्दरं, धन्यवादः। छात्रैः आयोजितः सांस्कृतिककार्यक्रमः अधुना समाप्तः। कार्यक्रमस्य अन्तिमचरणः अपि आगतः। अधुना आभारप्रदर्शनार्थम् अहं विभागस्य मान्यां सहयोगी प्राध्यापिका डॉक्टर सुचित्रा ताजणे महोदयां प्रार्थये। नमो नमः। छात्राः विविधकार्यक्रमाणां रूपेण अत्र विविधकलागुणान् दर्शितवन्तः। तदनन्तरम् अधुना अहम् अत्र धन्यवादवितरणार्थम् उपस्थिता अस्मि। अद्य संस्कृतदिनसप्ताहस्य आयोजनं सफलीभूतम्। संस्कृतदिनकार्यक्रमस्य पूर्त्यर्थं परम्पराम् अनुसृत्य ऋणनिर्देशनाय मुम्बै विश्वविद्यालयस्य संस्कृतविभागतः च ऋतायणतः समुपस्थितास्मि। अद्य प्रमुखातिथिरूपेण अत्र भवन्तः डॉक्टर रवीन्द्रमोळे महोदयः सभाम् अलङ्कृतवन्तः। अत्र भवान् महोदयेन अतीव सरलतया सुगमतया उद्बोधनं कृतः। संस्कृते किं किं नास्ति, सर्वमेव अस्ति। कार्यबाहुल्यात् अविगणय्य अस्मासु अत्र भवन्तः उपस्थितवन्तः, तदर्थं धन्यवादः अनुगृहीतः वयम्। संस्कृतसप्ताहम् उपलक्ष्ये मुम्बै विद्यापीठस्य संस्कृतविभागद्वारा आयोजिते ऑनलाइन कार्यक्रमे नैके संस्कृतविद्वांसः स्व उद्बोधनं स्थापितवन्तः। अस्यां व्याख्यानमालायां डॉक्टर अभिराज राजेंद्र मिश्र, डॉक्टर गिरीश झा, डॉक्टर ब्रजकिशोर स्वाइन तथा युवा साहित्य अकादमी पुरस्कृता सुश्री श्रुति कानेटकर भगिन्याः अन्तर्भावः आसन्। तैः सर्वैः स्वबोधनम् अनेकविधं विषयम् अधिकृत्य स्थापितवन्तः। कार्यक्रमो अयम् ऑनलाइन माध्यमेन सञ्जातः। ते विद्वांसः धन्यवादार्हः। श्रोतृभिः विना किं शोभते सभा? अतः श्रोतारं प्रति धन्यवादान् प्रकटीकरोमि। योजकः तु दुर्लभः इति उक्तिम् अनुसृत्य अल्पोपाहारस्य पुरस्कारदाता आयोजकाः च सामान्यप्रशासनविभागस्य संस्कृतविभागस्य सहकारीजनाः अपि धन्यवादार्हः। दाता ग्रहीता प्रस्तौता छात्राः विशेषा अभिनन्दनीयाः च धन्यवादार्हाः एव। यदा कदाचित् आभारप्रकटनार्थे केषामपि नामधेयं विस्मृतं चेत् तेभ्यः धन्यवादान् अर्पयित्वा विरमामि अहम्। अधुना एका सूचना अस्ति। बहिः अल्पोपहारस्य व्यवस्था कृता अस्ति। तत् स्वीकृत्य एव गृहं प्रति गमनं कुर्वन्तु। पुनर्मिलनाय
धन्यवादः। किन्तु तत्पूर्वं मेधा भगिनी अत्र पसायदान् वदन्ति। विश्वात्मको अधुना देव एतद्वाग्यज्ञतोषितः अस्तु प्रसाददानं च एतत् कुर्यात् सतोषितः खलानां वक्रता यातु सत्संगे वर्धता रतिः अन्योन्यं चास्तु भूतानां स्निग्धं हार्दं च सौहृदं पापान्धतिमिरं यातु धर्मसूर्यः प्रकाशताम् यद्यच्च वाञ्छेत् लभतां सर्व एव तत् मालिकेश्वर निष्ठानां सर्वमङ्गलदायिनी भूतले चानवरतं तत्र सर्वभूतैः सदाप्यताम् जलकल्पतरूणां वा आरामाः सर्वकामदाः सजीवचिन्तामणयः पीयूषस्यार्णवाउत ये लाञ्छनाशश्चन्द्रमसः तापहीनाश्च भास्कराः ते सर्वे सज्जनाः सन्तु सर्वेषां बान्धवाः सदा अथ किं बहुनोक्तेन सुखैः सर्वैश्च पूरितं त्रैलोक्यं सततं भक्त्या भजताम् आदिपुरुषम् विशेषतश्च लोके अस्मिन् एतद्ग्रन्थोपजीविनः अदृष्टं दृष्टमिति च उभयं प्राप्नुर्युजयम् भवेद्दानं प्रसादोऽयम् इति विश्वेश्वरो वदत् तेन तद्वरदानेन ज्ञानेशः सुखितो भवत् ज्ञानेशः सुखितो भवत् ज्ञानेशः सुखितो भवत्। धन्यवादः। बहु उत्तमं। धन्यवादः। कार्यक्रमस्य रसास्वादः भवद्भिः अधुना एव गृहीतः। सः चित्तम् आनन्देन पूरयति, किन्तु उदरे ये मूषकाः उत्प्लवन्ति तेषां शमनार्थं तु सः न समर्थः। अतः भवतां कृते अल्पाहारस्य आयोजनं कृतम् अस्ति। कृपया अल्पाहारस्य आस्वादं यथेच्छं गृह्णातु। पुनर्मिलनार्थम् अद्य अत्र वयं विरामामः।
धन्यवादाः।